धर्म आशवेदाय जराय धर्म शीघ्रियाय शीघ्राय धर्म ऊर्व्याय धर्म शून्याय धर्मस्रोरस्याय दीप्याय नमः सोमराजे तोनिदः देवः धर्म पारो शादाते दुर्गाणि विश्वनावे विष्णुदत्ताजिस्मि ओम स्वाहा ओम भुवः ओम भुवः ओम स्वाहा ओम भुवः ओम भुवः ओम स्वाहा ओम जातवेदः सोमराजे तोनिदः देवः तरपारो शादाते दुर्गाणि विश्वनावे विष्णुदत्ताजिस्मि नमो ज्येष्ठाय जगनिष्ठाय नमः पूर्वजाय जापरजाय नमो मध्यमाय जावगल्भाय च नमो जघन्याय च बुद्ध्याय नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिष्ठवाय च नमः आजुषेधाय च आसुरधाय च नमः शूराय च अभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च जातवेदः सोमराजे सोनिदः देवः सनः पारो शादाते दुर्गाणि विश्वनावे